ಶಿವಾ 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 ಶಿವಾ
शिवा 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 शिवा
रिलैक्स, प्लीज बी सीटेड। सब जने कृपया बैठे ही रहें। पवमानस्सु वर्जनः पवित्रेण विचर्षणिः यः पोधासमुनातुमा पुनन्तु मा देवजनाः पुनन्तु मुनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीज्यते अग्ने क्रत्वा क्रतु गुम्रणो यत्ते पवित्रमर्चिषि अग्ने विदधमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवे पुनते देव्यागात् यस्ये बह्वे स्तनवो वीतपृष्ठाः तया पदन्तस्य धमाद्देशो वयज्ञस्यामपदयोरयीणाम् वैशा नरो रश्मिहर्मा पुनातु
प्राणेन शिरोमयो भोः द्यावा पृथिवी पयसा पयोभिः प्रतामरी यज्ञिये मा पुनीताम् बृहद्भिः सवितस्त्रिभिः वरिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुदता येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संभृतगुं रसम् सर्वगुं सपूतमश्नाति सदिदं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः संभृतगुं रसम् तस्मै सरस्वती दुहे क्षीरगुं सर्पिर्मधूदकम् पावमानीर्स्वस्त्यजनीः सुदुगाहि पयस्वतीः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगुं हितम् पावमानीर्दिशन्तु नः इमं लोकमथो अमुम् कामान् समर्थयन्तु नः देवैर्देवैः समाभृताः पावमानी स्वस्त्यजनीः सुदुघाहि कृतश्च्युतः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगुं हितम् येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रम् शतोऽद्यामगुं हिरण्मयम् तेन ब्रह्मविदो वयम् भूतं ब्रह्म पुनीमहे इन्द्रस्वनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीच्या यमो राजा प्रवृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भोर्भवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शङ्करचतुष्पदे ॐ शान्तिः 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 ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनः शृण्वन्नोतिभिः सीदसादनम् वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा कलशस्य मुखे विष्णुः कण्ठे रुद्रः समाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणाः स्मृताः उक्षोदसागराः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽथर्ववेदः सामवेदोऽह्यथर्वणः अङ्गैते ताः सर्वे कलशं समाश्रिताः गायत्री सावित्री शान्तिः पुष्टिकरे तथा आयान्तु देवपूजार्थं दुरितक्षयकारकाः नवे समुद्रा सरतस्तीर्थानि जलदानदाः गङ्गे जयमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं दत्तमसि
त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्तं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचारमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्तं चिन्मयः त्वमानन्दमयस्तं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं तैलयमेष्यति सर्वं जगदिदं त्वयि प्रत्येते तं भूमिरापो नलो निलो नभः तं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभोर्भवस्वरो गणादें पूर्वमुच्चार्य वर्णादेस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपम् ककारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् सगुंहिता सन्धिः सैषा गणेश विद्या गणकऋषिः नचरद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुरहस्तं पाशमङ्कुशधारिणं वरदं च वरदं हस्ते बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च दृष्ट्यादो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदरायै एकदन्ताय विघ्नविनाशिने शिने शिवसुताय श्रीवरदमूर्तये नमो नमः प्रजनने ब्रह्मातिष्ठतो पादयोर्विष्णुस्तिष्ठतो हस्तयोर्हरस्तिष्ठतो बाह्वोरिन्द्रस्तिष्ठतो जठरे अग्निस्तिष्ठतो हृदये शिवस्तिष्ठतो कण्ठे वसवस्तिष्ठन्तो वक्त्रे सरस्वती तिष्ठतो नासिकयोर्वायुस्तिष्ठतो नयनयोश्चन्द्रादित्यो तिष्ठेताम् कर्णयोरश्विनो तिष्ठेताम् लाटे रुद्रास्तिष्ठन्तो मूर्ध्नादित्यास्तिष्ठन्तो शिरसि महादेवस्तिष्ठतो शिखायां वामदेवस्तिष्ठतो पृष्ठे पिनाके तिष्ठतो पुरतः शूले तिष्ठतो पार्श्वयोः शिवाशङ्करो तिष्ठेताम् सर्वतो वायुस्तिष्ठतो
ततो बहिः सर्वतोऽग्निज्वालामाला प्रयुक्तस्तिष्ठतो सर्वे शृङ्गे सर्वा देवता यथा स्थानं तिष्ठन्तो मागुं रक्षन्तो अस्मान् सर्वान् रक्षन्तो ॐ अग्निर्मे वाजिश्रितः वाग्हृदये हृदयं मये अहममृते अमृतं ब्रह्मणे वायुर्मे प्राणे स्थितः प्राणो हृदये हृदयं मये अहममृते अमृतं ब्रह्मणे सूर्यो मे चक्षुषि स्थितः चक्षुरहृदये हृदयं मये अहममृते अमृतं ब्रह्मणे चन्द्रमा मे मनसि स्थितः मनोहृदये हृदयं मये अहममृते अमृतं ब्रह्मणे दिशो मे श्रोत्रे स्थिताः श्रोत्रगुं हृदये हृदयं मये अहममृते अमृतं ब्रह्मणे आपो मे रेतसि स्थिताः रेतो हृदये हृदयं मये अहममृते अमृतं ब्रह्मणे पृथिवी मे शरीरे स्थिता शरीरगुं हृदये हृदयं मये अहममृते अमृतं ब्रह्मणे ओषधिवनस्पतयो मे लोमसश्रिताः लोमानि हृदये हृदयं मये अहममृते अमृतं ब्रह्मणे इन्द्रो मे बले स्थितः बलगुं हृदये हृदयं मये अहममृते अमृतं ब्रह्मणे पर्जन्यो मे मूर्धः स्थितः मूर्धा हृदये हृदयं मये अहममृते अमृतं ब्रह्मणे ईशानो मे मन्यो स्थितः मन्युरहृदये हृदयं मये अहममृते अमृतं ब्रह्मणे आत्मा म आत्मनि स्थितः आत्मा हृदये हृदयं मये अहममृते अमृतं ब्रह्मणे पुनर्म आत्मा पुनरायुरागात् पुनः प्राणः पुनराकोतमागात् वैश्वानरो रश्मिभिर्वावृधानः अन्तस्तिष्ठत्वमृतस्य गोपाः आराधितो मनुष्यैस्त्वं सिद्धैर्देवासुरादिभिः आराधयामि भक्त्या त्वामाङ्ग्रहाण महेश्वर आत्मा वहन्तु हरयः सचेतसः श्वेतैरश्वैः सह केतवद्भिः वाताजवैर्बलवद्भिर्मनोजवैराजानि शीघ्रं मम हव्याय सर्वो ईशानमावाहयामि स्वामिं सर्वजगन्नाथ यावत्पूजावसानकम् तावत् त्वं प्रीतिभावेन लिङ्गेऽस्मिन् सन्निधिं कुरु अस्य श्रीरुद्रस्य प्रश्नस्य अनुष्टुप्छन्दः अघोरऋषिः अमृतानुष्टुप्छन्दः श्रीसङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः स एष परपुरुषस्य मृत्युञ्जय त्र्यम्बकरुद्रो देवता अग्निकृतचरमायामिष्टकायां सकलस्य रुद्राध्यायस्य श्रीरुद्रो देवता एका गायत्री छन्दः तिस्रोऽनुष्टुभः तिस्रः पङ्क्तयः सप्तानुष्टुभो द्वे जगत्यो परमेष्ठे ऋषिः जगते छन्दः अस्माकं सर्वेषां समस्तपापक्षयार्थे न्यासे विनियोगः ॐ अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः
ॐ दर्शपूर्णमासात्मने तर्जनेभ्यां नमः ॐ चातुर्मास्यात्मने मध्यमाभ्यां नमः ॐ निरूढभुजबन्धात्मने अनामिकाभ्यां नमः ॐ ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः ॐ सर्वकर्तात्मने कर्दलकरपृष्ठाभ्यां नमः ॐ अग्निहोत्रात्मने हृदयाय नमः ॐ दर्शपूर्णमासात्मने शिरसे स्वाहा ॐ चातुर्मास्यात्मने शिखायै वषटे ॐ निरूढभुजबन्धात्मने कवचाय हुम् ॐ ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषटे ॐ सर्वकर्तात्मने अस्त्राय भटे भूर्भुवस्सुरोऽमिति दिग्बन्धः ध्यानम् आपाताननमस्फुरज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः हस्तोकावृतमेकमीशमलिशं रुद्रानुवाकाञ्जपं ध्याये दीप्सिद्धये ध्रुवपदं विप्रोभिषिञ्चेच्छिवम् ब्रह्माण्डव्याप्तदेहा भसितहिमरुचा भासमाना भुजङ्गैः कण्ठे काला कबर्दा चण्डकोदण्डहस्ताः रुद्राक्षपोषाः प्रगणवयहराः शाम्भवा मूर्तिभेदा रुद्रा श्रीरुद्रसूक्तप्रकटितविभवानः प्रयच्छन्तु सौख्यम् कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ते तन्मे मनः शिवसङ्कल्पमस्तु शुद्धस्फटिकसङ्काशं शुद्धविद्याप्रदायकम् शुद्धं पूर्णं चिदानन्दं सदाशिवमहं भजे ॐ शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सोश्च मे प्रसोश्च मे सीरञ्च मे लयश्च मरुतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे इडादेवहोर्मनर्यज्ञनेर्बृहस्पतिरुक्था मदानिशगुंसि षद्विश्वे देवाः सोक्तवाचः पृथिवीमातर्मामाहिगुंसे मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगुं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरो नुमदन्तु ॐ शान्तिः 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 ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यात इषः शिवतमा शिवं बभूवते धनुः शिवा शरव्या यादवतया नो रुद्रमृडया याते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशीः यामिषं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रतां कुरु पाहि गुंसेः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत् अध्यवोचदधिभक्ता प्रथमो देव्योऽभिषग अहेगश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असो यः साम्रो अरुण उत बभ्रस्व मङ्गलः ये चैवागुं रुद्रा अभितो दिक्षश्रिताः सहस्रशो वैशागुं हेड ईमहे
असोयोपसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वाभूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्तानो हन्तेभ्यो करन्नवः प्रमुञ्च धन्वनस्तमुभयोरार्त्नियोर्जा याश्च ते हस्तैषवः पराता भगवो वपा अवदत्यधनुस्तगुं सहस्राक्षशते शुधे निषेर्य शल्यानां मुखा शिवो नः सुमना भवा विद्यन्धनः कपर्दिनो विशल्यो बाणवागुम् उत अनेशन्नस्येषव आभुरस्य निषङ्गतिः या ते हेतिर्मे धृष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्तमयक्ष्मया परिभुजा नमस्ते अस्तायुधायानादताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्त विश्वतः अथो यैषधस्तवारे अस्मन्निधे हितम् श्रीशम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय मते पथीनां पतये नमो नमो बभ्रुषाय व्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेप्ते जगतां पदये नमो नमो रुद्राय तताविने क्षेत्राणां पदये नमो नमः सूताय हन्त्याय वनानां पदये नमो नमो रोहिताय स्थपदये वृक्षाणां पदये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पदये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पदये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पदये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पदये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पदये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पदये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पदये नमो नमो परिवञ्चते स्तायूनां पदये नमो नमो निचेरवे परिचरायारण्यानां पदये नमो नमः स्रकावेभ्यो जिघागुंसद्भ्यो मुष्णतां पदये नमो नमो सिमभ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पदये नमो नम उष्णीषिणे गिरिचराय कुलञ्चानां पदये नमो नम इषुमभ्यो धन्वाविभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः सपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च
वो नमो नमः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नम आव्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्यस्त्रगम्हतेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नम इषकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयभ्यः शनेभ्यश्च वो नमो नमश्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च कवर्दिने च व्यप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिजाय च शिबिविष्टाय च नमो मेढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नम आशवे चाचिराय च नमः श्रीघ्र्याय च शेभ्याय च नम ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो जाम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय क्षाय च नमः श्रवाय च प्रतिश्रवाय च नम आशुषेणाय चाशुरथाय च नमः शूराय चावभिन्दते च नमो वर्पिणे च वरोथिने च नमो बिल्बिने च कवचिने च नमः श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धिष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमस्तेष्णेशवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सोद्याय च सरस्याय च नमो नाब्जाय च वैशन्ताय च नमः कोप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम ईर्ध्याय च दप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय
मयस्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेऽर्थ्याय च कूल्याय च पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नम आतार्याय च लाभ्याय च नमः शस्याय च भेन्याय च नमः सिगत्याय च प्रवाह्याय च नम इरण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठाय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरिप्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च सूर्व्याय च नमः पर्ण्याय च पर्णशब्दाय च नमोपगुरमाणाय चाभिघ्नते च नम आखिदते च प्रखिदते च नमो वह्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः द्रापे अन्धतस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्बारोमो येषां किञ्चनाममते जाते रुद्रशिवा तनोर्शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तपसे कपर्दिने क्षयब्दीराय प्रभरामहे मतिम् यथा नश्यमसद्दिपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्कृधे क्षयब्दीराय नमसा विधेमते यच्छं दयोश्च मनुरायजे पिता ददस्यामतवरुद्रप्रणीतौ मानो महान्तमुत मानो अर्भकं मान उक्षन्तमुत मान उक्षितम् मानो वधेः पितरं वोत मातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधेर्हविष्पन्तो नमसा विधेमते आरात्ते गोघ्न उत वोरुषघ्ने क्षयब्दीराय सुन्दमस्मेते अस्तु रक्षा च नो अधिजदेव ब्रोह्यधाजनः शर्म यच्छब्दिवरहाः स्तुहे श्रुतङ्गर्तसदञ्जुवानं मृगन्न भीम उपहत्तुमग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवमन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणक्तु परित्तेषस्य दुर्मतिरघायोः अवस्थिरा मघवद्भ्यस्तनुष्वमेढ्यस्तोकायतनजाय मृडजा मेढष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोन्यमस्त्वन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृधे सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम्
तेषागुं सहस्रयोजने बधन्वानि तन्मसे अस्मिन्महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्चिदिगण्ठाः शर्वा अधः क्षवाचराः नीलग्रीवाश्चिदिगण्ठादिपगो रुद्रा उपस्थिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कवर्दिनः ये अन्येषु विविद्धन्ति पात्रेषु पिबतो जनान् ये पथां पथि रक्षय ऐलभृतायव्युधः ये तीर्थानि प्रचरन्ति सृगावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदिचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु तेऽयं दुष्मो यश्च नो द्वेष्टितं वोजम्भे दधामि त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षेयमामृतात् यो रुद्रो अग्नौ यो अप्सु य ओषधेषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु त्वमोष्टुहयस्य शस्सु धन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वामहेशो मनसाय रुद्रन्नवोभिर्देवमसुरन्दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्शनः ये ते सहस्रमयुतं पाशा मृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकाः तेनान्नेनाप्यायस्व सदाशिवो ॐ अग्ना विष्णो सयोषसे मा वर्धन्तु वाङ्गिरः द्युम्नेर्वाजेभिरागतम् वाजश्च मे प्रथवश्च मे प्रयतिश्च मे प्रथितिश्च मे धेतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च म आधेतञ्च मे वाक्च मे मनश्च मे चक्षश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च ममो मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनोश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोगुंषि च मे शरीराणि च मे ज्येष्ठं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे जेमा च मे च मे प्रथिमा च मे वृष्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे तुषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे
सुतं च मे भविष्यच्च मे सुगं च मे सुपथं च मरुद्धं च मरुद्धिश्च मे क्लृप्तं च मे क्लृप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सोश्च मे प्रसोश्च मे सीरं च मे रयश्च मरतं च मे मृतं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुगं च मे शयनं च मे सोषा च मे सुदिनं च मे ऊर्च मे सोनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सग्धिश्च मे सपेतिश्च मे कृशिश्च मे वृष्टिश्च मे जैत्रं च म औद्भिद्यं च मे रजश्च मे राजश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे कूजवाश्च मे नं च मे क्षुच्च मे व्रीहयश्च मे आश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे सीसं च मे त्रपुश्च मे श्यामं च मे लोहं च मे अग्निश्च म आपश्च विरुधश्च म ओषधयश्च मे कृष्णपच्यं च मे कृष्णपच्यं च मे ग्राम्याश्च पशव आरण्याश्च यज्ञेन कल्पन्तां वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च म एमश्च म इतिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्रष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे श्विनौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी इन्द्रश्च मे तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगुंशश्च मे रश्मिश्च मे दाभ्यश्च मेऽधिपतिश्च म उपागुंशश्च मेऽन्तर्जापश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म श्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्धी च म आग्रेणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे नरश्च मरुतग्रहाश्च मे दिग्राह्याश्च म ऐन्द्राग्नश्च मे वैश्वदेवश्च मरुत्ततीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे भूष्णश्च मे वतश्च मे हार्योजनश्च मे इध्मश्च मे बर्हिश्च मे वेदिश्च मे धिष्णियाश्च मे चमसाश्च मे ग्रावाणश्च मे सर्वश्च म उपरवाश्च मे धिषवणे च मे द्रोणकलशश्च मे वायव्यानि च मे बोधभश्च म आधवनीयश्च म आग्नेध्रं च मे हविर्धानं च मे ग्रहाश्च मे सतश्च मे पुरोडाशाश्च मे पजताश्च मे वभृतश्च मे स्वगाकारश्च मे
अग्निश्च मे गर्भश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मेऽश्वमेधश्च मे पृथिवी च मे दितिश्च मे द्योश्च मे चक्वरीरङ्गुलयो दिशश्च मे यज्ञेन कल्पन्तामृक्च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुतश्च मे व्रतं च मे होरात्रयो वृष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेता गर्भाश्च मे वत्साश्च मे त्रविश्च मे त्रवी च मे दित्यवाच्च मे दित्यौ पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्जवाच्च मे तुर्जौ पष्ठवाच्च मे पष्ठौ हे च म उक्षा च मे वशा च मर्षभश्च मे वेहश्च मे नड्वां च मे धेनुश्च म आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पतां व्यानो यज्ञेन चक्षुर्यज्ञेन कल्पता श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग्यज्ञेन कल्पतामात्मा यज्ञेन कल्पता यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे षोडश च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्च पिजश्च क्रतुश्च सुवश्च मूर्धा च व्यष्णयश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च इडादेवहोर्मनुर्यज्ञने बृहस्पतिरुक्था मदानिशगुंसषद्विश्वे देवाः सोक्तवाचः पृथिवीमा हिगुंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै ॐ शान्तिः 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 ॐ अग्निहोत्रात्मने हृदयाय नमः ॐ दर्शपूर्णमासात्मने शिरसे स्वाहा ॐ चातुर्मास्यात्मने शिखायै वषट् ॐ निरूढपशुबन्धात्मने कवचाय हुम् ॐ ज्योतिष्टोमात्मने नेत्रत्रयाय भूषट् ॐ सर्वत्रात्मने अस्त्राय फट् भूर्भुवस्वरोमिति दिग्विमोकः शुद्धस्फटिकसङ्काशं शुद्धविद्याप्रदायकम् शुद्धं पूर्णं चिदानन्दं सदा शिवमहं भजे ॐ जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओश्च वृद्धे बहुलान उर्वे भवातोकायतनयाय संयोः विश्वानिनो दुर्गः जातवेदस्यं धन्ननावादुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोद्धविता तनूनाम् ऋतनाजितगुं सहमानमुग्रमग्निगुं हुवे परमास्तथस्थात् स नः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नाजिकमीट्यो अध्वरेषु सनाचहो दानव्यश्रुतत्सि
स्वाञ्चाग्ने तनवं विप्रयस्वास्मभ्यञ्जसो भगमायजस्व गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्रविष्णोर्णसञ्चरेम नागस्य पृष्ठमभिसंवसानो वैष्णवेन् लोकैहमादयन्तो कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गः प्रचोदयात् ॐ सं समिद्वसे वृषन्नग्ने विश्वान्यर्या इळस्पदे समिद्धसे स नो वसोऽन्याभरा सङ्गच्छद्धं संवदद्धं संभो मनांसि जानताम् देवाभागं यथा पूर्वे सञ्जानाना उपासते समानो मन्त्रः समितिः समानी समानं मनः सह चित्तमेषाम् समानं मन्त्रमभिमन्त्रयेव समानेन वो हविषा आचरोमि समानेव आगोतिः समाना हृदयानि वः समानमस्तु वो मनो यथा वस्तु सहासति ॐ नमो ब्रह्मणे नमो अस्तग्नये नमः पृथिव्ये नमो ओषधेभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ शान्तिः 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 आभिर्गेर्भिर्यदतो न ऊनमाप्यायय हरिवो वर्धमानः यदा स्तोत्रभ्यो महिगोत्रारुजासि भूयिष्ठभाजो अधते स्याम ब्रह्म प्रावादिष्मतन्नो माहासीत् ॐ शान्तिः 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 देवानां पतिरग्नियानां नक्षत्रमस्य हविषा विधेम मानः प्रजागुम्रेर्षण्मोत वीरान् हेते रुद्रस्य परिणो वृणक्तो आर्द्रा नक्षत्रं जुषतागुं हविर्नः प्रमुञ्चमानो दुरितानि विश्वा अपाहशकुं सन्नुदतामरातिम् नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय
ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय शिवाय नमः ॐ शिवाय नमः ॐ शिवाय त्रिदलं त्रिगुणाकारं त्रिनेत्रं त्रिनेत्रं क्षत्रियायुतं त्रिजन्मपाप संहारम् एकबिल्बं शिवार्पणम् एकबिल्बं शिवार्पणं नमः शिवाय शिवाय नमो नमो नमः
गंगाधर शंकर करुणाकर मामव भवसागर तारक गंगाधर शंकर करुणाकर मामव भवसागर तारक भो शंभो शिव शंभो स्वयंभो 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 गंगाधर शंकर करुणाकर मामव भवसागर तारक गंगाधर शंकर करुणाकर मामव भवसागर तारक भो शंभो शिव शंभो स्वयंभो शिव शंभो स्वयंभो निर्गुण परब्रह्म स्वरूप गम गम भूत प्रपंच रहित निर्गुण परब्रह्म स्वरूप गम गम भूत प्रपंच रहित निज गुण निहित नितांत अनंत निज गुण निहित नितांत अनंत निज गुण निहित नितांत अनंत आनंद अतिशय अक्षयलिंग निज गुण निहित नितांत अनंत आनंद अतिशय अक्षयलिंग भो शंभो शिव शंभो स्वयंभो भो शंभो शिव शंभो स्वयंभो धिमित धिमित धिमि धिमि किट किट तोम तोम तरि किट किट तोम धिमित धिमित धिमि तरि किट तोम तरि किट तोम मतंग मुनिवर वंदित ईशा मतंग मुनिवर वंदित ईशा सर्व दिगंबर वेशित वेश नित्य निरंजन नित्य नटेश ईशा सवेशा सवेशा ईशा सवेशा सवेशा भो शंभो शिव शंभो स्वयंभो भो शंभो शिव शंभो स्वयंभो शिव शंभो स्वयंभो शिव शंभो स्वयंभो शिव शंभो स्वयंभो स्वयंभो शंभो शिव शंभो स्वयंभो शिव शंभो स्वयंभो शिव शंभो बोलो बोलो सब मिल बोलो ओम नमः शिवाय बोलो बोलो सब मिल बोलो ओम नमः शिवाय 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 ओम नमः
सब मिल बोलो ओम नमः शिवाय। बोलो बोलो सब मिल बोलो ओम नमः शिवाय। बोलो बोलो सब मिल बोलो ओम नमः शिवाय। बोलो बोलो सब मिल बोलो ओम नमः शिवाय। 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 झूठ जटा में गंगा धारी, झूठ जटा में गंगा धारी। झूठ जटा में गंगा धारी, झूठ जटा में गंगा धारी। ओ त्रिशूल धारी डमरू बजाए, त्रिशूल धारी। Every culture and tradition believed in the power of the collective to bring about a positive impact on the world. This power is amplified when people come together and meditate. Gurudev envisioned the Bangalore Ashram to be a place where people from all over the world will come and meditate. In the last few decades, millions have experienced peace and happiness in the ashram. Contribute towards the building of Dhyan Mandir, a one-of-a-kind architectural marvel with a capacity of 20,000 people that will be a beacon of peace and positivity for generations to come. धारी झूठ जटा में गंगा धारी, ओ त्रिशूल धारी डमरू बजाए, त्रिशूल धारी डमरू बजाए, ओ डम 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 डमरू बजाए, डम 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 डमरू बजाए, डम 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 डम